ओम गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। नमो नमः। मम नाम शम्भुप्रकाशो भट्टः वर्तते। अहं सम्प्रति काश्याम् अध्ययनं करोमि। अहं मूलतः उत्तराखण्डतः अस्मि। मम प्राथमिकी शिक्षा मम ग्रामे सञ्जाता। पूर्वमध्यमातः उत्तरमध्यमापर्यन्तं हरिद्वारतः मम शिक्षा संपूर्णा जाता। ततः पश्चात् अहम् अध्ययनाय काशीम् आगतवान्। काशी हिन्दुविश्वविद्यालयतः शास्त्रिकक्षा आचार्यकक्षा च संपूर्णा जाता। इदानीम् अहं केन्द्रीयसंस्कृतविश्वविद्यालयस्य शोधच्छात्ररूपेण उपस्थितोऽहम्। इदानीं शोधकार्यस्य सम्पादनाय शोधकरणाय असाइनमेंट रूपेण कश्चन विषयः उपस्थाप्यते। मम विषयः व्याकरणविषयः वर्तते। अतः व्याकरणविषयमादाय किञ्चित् प्रस्तौमि। परिभाषेन्दुशेखरः नामकः एकः ग्रन्थः वर्तते। तस्मिन् ग्रन्थे अनेकाः परिभाषाः वर्तन्ते। अस्मिन् ग्रन्थे परिभाषेन्दुशेखरे ग्रन्थे त्रीणि प्रकरणानि वर्तन्ते। प्रथमं प्रकरणं वर्तते शास्त्रसम्पादन उद्देश्यनामकं प्रकरणं। द्वितीयं प्रकरणं वर्तते बादबीजनामकं प्रकरणं। तृतीयं प्रकरणं वर्तते शास्त्रशेषनामकं प्रकरणं वर्तते। तत्र प्रथमं शास्त्रसम्पादन उद्देश्यनामकप्रकरणस्य प्रथमम् उपन्यासः कथं कृतः, बादबीजनामकप्रकरणस्य प्रथम उपन्यासः कथं न कृतः इति जिज्ञासोदेति सर्वेषां मनसि प्रायेण। परन्तु तत्र यदा शास्त्रस्य सम्पत्तिः भवति, शास्त्रस्य सम्पादनं भवति, तदा एव शास्त्रस्य बाधः सम्भवति, बाधस्य औचित्यम् आगच्छति। अतः प्रथमं शास्त्रस्य सम्पादनम् अवश्यमेव करणीयम्, अनन्तरं शास्त्रस्य बाधः भवति। अतः शास्त्रसम्पत्तिमन्तरा शास्त्रस्य बाधः नैव सम्भवति। अतः ग्रन्थकृता नागेशभट्टेन प्रथमं शास्त्रसम्पादन उद्देश्यनामकं प्रकरणं कृतम्। अनन्तरं च बादबीजनामकं प्रकरणं कृतम्। अनयोः प्रकरणयोः अवशिष्टाः याः परिभाषाः वर्तन्ते तासां परिभाषाणां संग्रहः अन्तिमे प्रकरणे कृतम्। तत्र अन्तिमं प्रकरणं वर्तते शास्त्रशेषप्रकरणम्। अवशिष्टानां परिभाषाणां संग्रहः तस्मिन् अन्तिमे प्रकरणे वर्तते। अत्र परिभाषायाः लक्षणं किम् इति प्रथमं तावत् मनसि आगच्छति। परिभाषायाः लक्षणं तत्र भूतिकारेण तात्याशास्त्री महाभागेन लिखितं। संकेतग्राहकभिन्नत्वे सति शब्दधर्मिकसाधुत्वप्रकारक शास्त्रजन्य अप्रामाण्यज्ञानानास्कन्दितबोधे सहकारित्वेन मुन्यविपरीतत्वे सति पाणिन्युच्चरितभिन्नत्वं व्याख्ये परिभाषात्वम्। अत्र अस्मिन् ग्रन्थे पठिताः याः परिभाषाः वर्तन्ते तासां परिभाषाणां लक्षणं वर्तते। परिभाषालक्षणं परिभाषासूत्राणि अपि वर्तन्ते। तेषु परिभाषासूत्रेषु लक्षणं न गच्छेत्, अपितु व्याख्ये परिभाषाः याः वर्तन्ते परिभाषेन्दुशेखरनामके ग्रन्थे तासु परिभाषासु एव लक्षणस्य सङ्घटनं स्यात्, तल्लक्षणं वक्तव्यम् इति कृत्वा इति भूतिकारेण लक्षणम् उक्तम्। तत्र परिभाषासूत्रेषु लक्षणस्य सङ्घटनं न स्यात्, तदर्थं भूतिकारेण संकेतग्राहकभिन्नत्वम् इति दत्तं। संकेतग्राहकाणि संज्ञासूत्राणि भवन्ति। अतः तत्र संज्ञासूत्रेषु यथा वृद्धिरादेश इत्यादीनि सूत्राणि वर्तन्ते,
तेषु सूत्रेषु लक्षणस्य सङ्घटनं न स्यात्, तत्र दोषः न स्यात्। तदर्थं भूतिकारेण संकेतग्राहकभिन्नत्वं दत्तम्। अतः व्याख्ये परिभाषायां तु संकेतग्राहकभिन्नत्वं नास्ति, अतः दोषः नास्ति। यदि संकेतग्राहकभिन्नत्वं न दीयते चेत् तर्हि अतिव्याप्तिदोषः समापतति। तस्य वारणाय संकेतग्राहकभिन्नत्वं दत्तम्। तथैव अस्मिन् लक्षणे शब्दधर्मिक साधुत्वप्रकारक शास्त्रजन्य अप्रामाण्यज्ञानानास्कन्दितबोधे सहकारित्वेन मुन्यभिप्रेतत्वे मुनीनाम् अभिप्रेतत्वम् अपि आसु परिभाषासु वर्तते एव। शास्त्रजन्य शब्दधर्मिक साधुत्वप्रकारक शास्त्रं यथा विधिसूत्राणि भवन्ति, अयं शब्दः साधु, अयं शब्दः असाधु इत्यादि विधिसूत्रेषु परिभाषाः गच्छन्ति। तत्र अतः विधिसूत्रेषु शब्दधर्मिक साधुत्वप्रकारकबोधे शास्त्रजन्य अप्रामाण्यज्ञानानास्कन्दितबोधे सहकारिणः अपि परिभाषाः भवन्ति। अनन्तरं च मुनीनाम् अभिप्रेताः अपि अभिप्रेतत्वमपि परिभाषासु वर्तते एव। पाणिनि उच्चरितभिन्नत्वमपि वर्तते। अस्मिन् ग्रन्थे पठिताः याः परिभाषाः वर्तन्ते ताः परिभाषाः पाणिनिभिः नोच्चरितं, तेषाम् उच्चारणं, तासां परिभाषाणाम् उच्चारणं पाणिनिभिः नैव कृतम्। अतः पाणिनि उच्चरितभिन्नत्वमपि गच्छति। अतः लक्षणस्य सङ्घटनं भवति। अत्र पुनः आशंका भवति, पाणिनि उच्चरितभिन्नत्वं पदं नैव दत्तं, यतोहि यदि संकेतग्राहकभिन्नत्वम् इति नैव दातव्यं, पाणिनि उच्चरितभिन्नत्वम् इति दानेनैव सर्वमपि लक्षणस्य सम्यक्तया सङ्घटनं भविष्यत्येव। यतोहि पाणिनि उच्चरितभिन्नत्वम् इति कथनेनैव संज्ञासूत्राणां व्यावृत्तिः भवत्येव। अतः संकेतग्राहकभिन्नत्वस्य उपादानं किमर्थम् इत्याकाङ्क्षायाम् उच्यते। यदि लक्षणं व्याख्ये परिभाषाणां लक्षणं क्रियते संकेतग्राहकभिन्नत्वम् इति परित्यज्य शब्दधर्मिक साधुत्वप्रकारक शास्त्रजन्य अप्रामाण्यज्ञानानास्कन्दितबोधे सहकारित्वेन मुन्यभिप्रेतत्वे सति पाणिनि उच्चरितभिन्नत्वम् इत्येव लक्षणं स्वीक्रियते चेत् तर्हि पाणिनि उच्चरितभिन्नत्वम् इति कथनेनैव संज्ञासूत्राणां व्यावृत्तिः स्वयमेव भवति। पुनः संकेतग्राहकभिन्नत्वं किमर्थं दत्तम् इति जिज्ञासा उदेति। इति जिज्ञासायाम् उच्यते, यदि पाणिनि यदि संकेतग्राहकभिन्नत्वम् इति न दीयते चेत् तर्हि एकं वार्तिकं वर्तते वा नामधेयस्य। अनेन वार्तिकेन नामधेयस्य वृद्धसंज्ञा भवति। अतः संज्ञा विधायकं वार्तिकमपि वर्तते, तच्च वार्तिकं पाणिनि उच्चरितभिन्नत्वं वर्तते एव वार्तिककारेण उक्तत्वात्। अतः तत्रापि लक्षणस्य सङ्घटनं भवति। अतः अतिव्याप्तिदोषः समापतति। तस्य दोषस्य परिहाराय तत्र वार्तिके लक्षणं न गच्छेत्। तदर्थं संकेतग्राहकभिन्नत्वम् अवश्यमेव अभ्युपेयम्। अस्मिन् ग्रन्थे त्रीणि प्रकरणानि वर्तन्ते। प्रथमं प्रकरणं वर्तते शास्त्रसम्पादन उद्देश्यनामकं प्रकरणं। शास्त्रसम्पादन उद्देश्यनामके प्रकरणे शास्त्रसम्पादन उद्देश्यनामकं प्रकरणं व्याख्यानतो विशेषप्रतिपत्तिः नैसन्देहादलक्षणम् इत्यतः आरभ्य एकदेशविकृतम् अनन्यवत् इत्यन्तं वर्तते। अतः अस्मिन् प्रकरणे एव आदौ परिभाषा वर्तते, व्याख्यानतः विशेषप्रतिपत्तिः नैसन्देहादलक्षणम् इति परिभाषामादाय किञ्चित् वक्तुम् उपक्रमे। अत्र पुनः जिज्ञासा उदेति,
अस्याः एव परिभाषायाः प्रथमोपन्यासः कथं कृतः, अन्यासां परिभाषाणां प्रथमः उपन्यासः कथं न कृतः इति जिज्ञासा उदेति। यथा व्याख्यानतो विशेषप्रतिपत्तिः नैसन्ध्यादलक्षणम् इति परिभाषायाः उपन्यासः प्रथमोपन्यास अर्हता अस्यां परिभाषायां कथं वर्तते, अन्यासां परिभाषाणां प्रथमोपन्यास अर्हता कथं नास्ति इति जिज्ञासायाम् उच्यते। इयं परिभाषा तात्पर्यनिर्णायिका वर्तते। अतः तात्पर्यं सर्वशास्त्रोपकारकं, तात्पर्यं सर्वेषां शास्त्राणाम् उपकारकं भवति। तस्मात् प्रथमोपन्यासः अस्य परिभाषायाः कृतः। अपि च इयं परिभाषा भगवता शिवेन उच्चारिताः ये अनुबन्धाः वर्तन्ते तैः अनुबन्धैः ज्ञापिता इयं परिभाषा वर्तते। अतः अस्यां परिभाषायाम् अभ्यर्थितत्वं वर्तते, श्रेष्ठ्यं वर्तते। तस्मात् श्रेष्ठत्वात् समाजेपि लोकेपि दृश्यते। श्रेष्ठानाम् अग्रे सन्निवेशः भवति। ये श्रेष्ठाः भवन्ति, ये पूज्याः भवन्ति, तेषां सन्निवेशः, तेषां स्थानं सर्वेषाम् अग्रे भवति। तथैव इयमपि परिभाषा भगवता शिवेन उच्चारिताः ये अनुबन्धाः वर्तन्ते णकारादयः, तैः णकारादिभिः अनुबन्धैः ज्ञापितत्वात् अस्याः परिभाषायाः उपन्यासः प्रथमं कृतम्। अतः प्रथमोपन्यास अर्हता अस्यां परिभाषायां वर्तते। तस्मात् अस्याः परिभाषायाः प्रथमोपन्यासः कृतः। अस्याः परिभाषायाः अवतरणत्वेन नागेशभट्टेन लिखितं वर्तते। ननु अयूण् लण् सूत्रयोः णकारद्वयस्य एव उपादानेन आण् इण् ग्रहणेषु सन्देहात् अनिर्णयो अत आह इति लिखितं वर्तते। अत्र अण् इण् लण् अयूण् सूत्र, लण् च अयूण् च इति लण् अयूणि ते च सूत्रे च इति अयूण् लण् सूत्रे इति अत्र द्वन्द्वसमासः वर्तते। द्वन्द्वान्ते श्रूयमाणं पदं प्रत्येकं न विसम्बध्यते इति रीत्या सूत्रशब्दस्य प्रत्येकं सह प्रत्येकं प्रत्येकेन सूत्रेण प्रत्येकेन सह सम्बन्धः भवति। अतः लण् सूत्रे अयूण् सूत्रे च इत्यर्थः आगच्छति। तत्र णकारद्वयस्य उपादानेन इत्यत्र णकारद्वयः प्रत्येकस्मिन् सूत्रे णकारद्वयः नास्ति। अतः णकारद्वयं नास्ति। तस्मात् असम्भवात् अत्र द्वन्द्वसमासः भवितुं नार्हति इति जिज्ञासायाम् उच्यते। अत्र णपदं विद्यमानकारपरं वर्तते इति कृत्वा भूतिकारेण समाधानं विहितम्। अत्र लण् सूत्रे अयूण् सूत्रे उभयोः सूत्रयोः मध्ये णकारद्वयस्य उपादानं वर्तते। अतः अत्र अण् इण् ग्रहणेषु अण् गृह्यते यस्मिन् तत् अण् ग्रहणम्, इण् गृह्यते यस्मिन् तत् इण् ग्रहणम्। अत्र अण् प्रत्याहार ग्राहकं सूत्रम्, इण् प्रत्याहार ग्राहकं सूत्रं यानि वर्तन्ते सूत्राणि, तेषु सूत्रेषु अत्र जिज्ञासा भवति। अण् पदेन अण् प्रत्याहारः परणकारं यावत् गृह्यते आहुस्वित् पूर्वणकारं यावत् गृह्यते इति जिज्ञासा भवत्येव इति सन्देहः भवति। तत्र अण् पदेन परणकारं यावत् आहुस्वित् पूर्वणकारं यावत् इति जिज्ञासायाम् इयं परिभाषा आगच्छति। व्याख्यानतः विशेषप्रतिपत्तिः नैसन्देहादलक्षणम्। तात्पर्यसन्देहात् अनिर्णयः। अतः अण् इण् ग्रहणेषु अण् इण् ग्राहकाणि यानि सूत्राणि वर्तन्ते तेषु सूत्रेषु तात्पर्यस्य सन्देहात् अनिर्णयः। अनिर्णयः नाम शाब्दबोधाभावः। शाब्दबोधः न भवति। यदि केषाञ्चित् मते शाब्दबोधो भी स्यात् तर्हि सन्देहात्मकः शाब्दबोधः भविष्यति। अतः तत्र कश्चन उपायः कर्तव्यः येन सन्देहस्य
निवृत्तिः स्यात्, अतः शाब्दबोधः स्यात्, तदर्थं कश्चन उपायः विधेयः। अतः सन्देहः जातः, तात्पर्यनिर्णयः सन्देहः जातः, अतः शाब्दबोधः न भवति इति इत्युक्तं। तत्र अनेन ग्राहकेषु सूत्रेषु तेषां सूत्राणां शाब्दबोधः न भवति इति आगच्छति। इदानीं कश्चित् उच्यते तत्र सन्देहः तदा एव भवति यदा सङ्केतभेदः भवति। अत्र तु सङ्केतभेदः एव नास्ति, शक्तेः भेदः एव नास्ति, अतः शक्तेः भेदस्य अभावात् तत्र सन्देहः नैव भवति। अतः सन्देहस्तु तत्रैव भवति यत्र सङ्केतभेदः भवति। कथमिति चेत् तत्र आदिरन्तेन सहिता अनेन सूत्रेण अण्पदस्य अकारादिणान्तसमुदायघटकेषु अण्पदं सक्तं वर्तते इति आदिरन्तेन सहिता अनेन सूत्रेण बोधितं वर्तते। अतः शक्तेः भेदः नास्ति, अतः शक्तेः भेदस्य अभावात् अत्र सन्देहः न भवति। तात्पर्यस्य सन्देहः नास्ति, सन्देहस्य अभावात् शाब्दबोधः भावः नास्ति, अपि तु शाब्दबोधः भवत्येव। आदिरन्तेन सहिता अनेन सूत्रेण आद्यन्त घटित समुदाय घटक वर्णानां बोधः भवति। अतः अण्पदेन तत्र अकारादिणान्त समुदाय घटक वर्णानां बोधः भवति। अतः अण्पदम् अकारादिणान्त समुदाय घटकेषु सक्तं वर्तते। अतः एका एव शक्तिः, अकारादिणान्त समुदाय घटकत्वम् इत्येव अण्पदस्य शक्तिः वर्तते इत्यत्रैव। अतः तत्र शक्तेः भेदः नास्ति, तस्मात् अत्र सन्देहः न भवति, अतः शाब्दबोधः भवत्येव। न हि पशुपदं शृण्वन् श्वेतलाङ्गुलावच्छिन्न बोधतात्पर्येण उदचीचरत्, पीतलाङ्गुलावच्छिन्न बोधतात्पर्येण उदचीचरत् इति कस्यचिदपि मनसि सन्देहः न भवति। तथैव अत्रापि अण्पदं पूर्वणकारेण परणकारेण यावत् इति सन्देहः न भवति। अतः शक्तेः ऐक्यात् एकमेव शक्तिः वर्तते, तस्मात् सन्देहः न भवति। एवं सति पर्णकारं यावत् यदि अण्पदेन पर्णकारं यावत् गृह्यते तर्हि व्यापकं वर्तते, पूर्वणकारं यावत् गृह्यते तर्हि व्याप्यत्वं वर्तते। अतः व्यापकत्वात् पर्णकारं यावत् स्वीक्रियते चेत् पूर्वणकारस्य वैयर्थ्यापत्तिः, अतः तन्न स्वीक्रियते। पूर्वणकारं यावत् अण्पदम् अण्प्रत्याहारः स्वीक्रियते तर्हि अ इ उ एतत् तृतीय वर्णवृत्ति अन्यतमत्वावच्छिन्ने अण्पदं सक्तं भवति। यदि पर्णकारं यावत् पर्णकारं यावत् अण्प्रत्याहारः स्वीक्रियते चेत् तर्हि चतुर्दश वर्णवृत्ति अन्यतमत्वावच्छिन्ने सक्तम् इति भवति। अत्र अन्यतमत्वस्य प्रवेशात्, अन्यतमत्वं नाम तद्भिन्नभिन्नत्वम्, अत्र जगतः प्रतियोगितया प्रवेशात् महद् गौरवं वर्तते। तस्मात् अस्माभिः कश्चन प्रयासः, कश्चन यत्नः करणीयः। स च यत्नः कः इत्याकाङ्क्षायां भूतिकारेण उक्तं वस्तुतस्तु इत्यनेन तत्र आदिरन्तेन सहिता अस्य सूत्रस्य अर्थः कृतः। तत्र आदिरन्तेन सहिता अस्मिन् सूत्रे आदिपदम् आदिसदृशे लाक्षणिकम्, अन्त्यपदम् अन्त्यसदृशे लाक्षणिकं, तथा च अर्थः कृतः अन्ते सदृशेन सहिता आदिसदृशः स्वघटकानि यौगिकसादृश्यप्रतियोगित्वेन विवक्षितवर्णनिष्ठान्ततानिरूपकसमुदायस्य स्वघटकानुयौगिकसादृश्यप्रतियोगित्वेन विवक्षितवर्णनिष्ठ आदितानिरूपकसमुदायस्य घटकानां संज्ञा इति। अयमर्थः यदि सिद्धान्तकौमुद्यां लिखितः यः अर्थः वर्तते, अन्ते नितासः आदिः मध्यगानां बोधकः स्यात् इत्यर्थः स्वीक्रियते चेत् तर्हि अन्तेन इतासः आदिः अत्र कुत्रापि न मिलति। अन्त्य वर्तते यथा अयोजघटकचकारः, तेन सह आदिः, अत्र अच् इत्यत्र अ इति नैव वर्तते।
अपि तु सूत्रे वर्तते इको एणचि इत्यत्र अच् इत्यत्र वर्तते तच्च चकारः इत्संज्ञकः नास्ति इति कुत्रापि न मिलति। तस्मात् सूत्रस्य परिष्कृतः अर्थः कृतः अन्ते सदृशं शयित आदिसदृशः स्वघटकानुयोगी सादृश्च प्रतियोगित्वेन विवक्षितवर्णनिष्ठान्तता निरूपकसमुदायस्य स्वघटकानुयोगी सादृश्य प्रतियोगित्वेन विवक्षितवर्णनिष्ठ आदिता निरूपकसमुदायस्य घटकानां संज्ञा। अस्य संघटनं क्रियते यथा अन्ते इति वर्तते अण् इति अयोन् इत्यत्र अण् इत्यत्र अन्ते इति वर्तते णकारः अन्ते सदृशः वर्तते उरण्डपरः इत्यत्र अण् घटकणकारः तेन सहितः आदिः वर्तते अयुन् घटककारः तत्सदृशः वर्तते अण् घटककारः अतः अन्ते सदृशेन सहितः आदिसदृशः अण् इति वर्तते। स्व अण् इति वर्तते स्वघटकः णकारः वर्तते स्वघटकानुयोगिक सादृश्य प्रतियोगित्वेन विवक्षितवर्णः वर्तते अयुन् घटकणकारः तन्निष्ठ अन्तता निरूपक समुदायः वर्तते अकारादिणान्त समुदायः। स्वं वर्तते अण् इति तद्घटकः अकारः वर्तते स्वघटकानुयोगिक सादृश्य प्रतियोगित्वेन विवक्षितवर्णः वर्तते अयुन् घटककारः। यत्र सादृश्यं स अनुयोगी यस्य सादृश्यं स प्रतियोगी अत्र णकारस्य सादृश्यं गृह्यते अतः अयुन् घटकणकारस्य सादृश्यं गृह्यते अतः अयुन् घटकणकारः प्रतियोगी भवति। यत्र सादृश्यं स अनुयोगी अण् उरण्डपरः इत्यत्र यः अण् वर्तते तत्र सादृश्यं गृह्यते अतः अण् इत्यत्र णकारोपि अनुयोगी अण् इत्यत्र अकारोपि अनुयोगी अतः अयुन् इत्यत्र णकारः प्रतियोगी अकारोपि प्रतियोगी अकारस्य सादृश्यं गृह्यते णकारस्यापि सादृश्यं गृह्यते अतः उभौ अणपि अयुन् घटक अकारोपि प्रतियोगी णकारोपि प्रतियोगी वर्तते। तथैव स्व अण् इति स्वघटकः अकारः अण् घटकाकारः स्वघटकानुयोगी सादृश्य प्रतियोगित्वेन विवक्षितवर्णः अयुन् घटककारः तन्निष्ठादिता निरूपकसमुदायः अकारादिणान्तसमुदायः तस्य समुदायस्य अकारादिणान्तसमुदायस्य घटकानां संज्ञा भवति अण् इति। अतः अण्कथनेन अकारादिणान्तसमुदायघटकानां बोधः भवति। अतः अण् इत्यत्र अण्पदशक्यतावच्छेदककुक्षौ अयु एतत् तृतीय समुदायत्वमपि वर्तते अयु इत्यादि चतुर्थसमुदायत्वमपि वर्तते। यथा वृक्षत्व समानाधिकरण पीलुत्वं फलत्व समानाधिकरण पीलुत्वम् ऐक्यं वर्तते तथापि अर्थभेदः वर्तते अतः अर्थभेदात् शक्तिभेदः वर्तते। तथैव अत्रापि अण्पदस्य शक्तेः भेदः वर्तते तस्मात् शक्तिभेदात् भवति संदेहात् तात्पर्यसंदेहात् निर्णयः न भवति अर्थात् शाब्दबोधः न भवति। तस्मात् तस्य वारणाय तात्पर्यबोधः स्यात् शाब्दबोधः स्यात्। तदर्थं परिभाषाम् अवतारयति ग्रन्थकृत् नागेशभट्टः। व्याख्यानतो विशेषप्रतिपत्तिः न हि सन्देहात् अलक्षणम्। व्याख्यानात् सृष्टिकृतात् व्याख्यानात् संदेहस्य विशेषाद्यन्यतरार्थस्य इति मूले लिखितं। विशेषाद्यन्यतरार्थस्य नाम यत्र कोटिद्वयसंशये बहुकोटिकसंशये च व्याख्यानेन व्याख्यानात् व्याख्यानतः इत्यत्र पंचम्यर्थे तस्य प्रत्ययः वर्तते। अतः व्याख्यानात् सृष्टिकृतात् व्याख्यानात् प्रतिपत्तिः निश्चयः कर्तव्यः। असंदेहात् संदेहात् लक्षणं यदि संदेहः स्यात् तर्हि यल्लक्षणं भवति यस्सूत्रं वर्तते तत्र अननुष्ठापकं नैव कर्तव्यम् अनिर्णयाजनकं नैव कर्तव्यं। निर्णयाजनकं न भवति। संदेहात् लक्षणम्
अननुष्ठापकं न भवति। अननुष्ठापकं नाम निर्णयाजनकं, निर्णयस्य अजनकं। यतोहि सूत्राणि शास्त्राणि निर्णयस्य जनकानि भवन्त्येव स्वभावेनैव, आञ्जस्येन स्वभावेनैव स्वतः निर्णयस्य जनकानि शास्त्राणि भवन्ति। अतः यदि संदेहः स्यात् तर्हि व्याख्यानात् सृष्टिकृताम् आचार्याणां व्याख्यानात् संदेहस्य निवृत्तिः करणीया। यत्र कोटिद्वय संशये बहुकोटिक संशये च व्याख्यानात् सृष्टिकृताम् आचार्याणां व्याख्यानात् संदेहस्य निवृत्तिः करणीयः। संदेहात् लक्षणं सूत्रम् अननुष्ठापकं निर्णयस्य अजनकम् इति नैव भवति। अत्र शिष्टत्वं नाम शिष्टिकृतात् व्याख्यानात् इति लिखितं। शिष्टत्वं नाम निखिल शब्द धर्मिक साधुत्व प्रकारक यथार्थ ज्ञानवान यह भवति सह शिष्टः वर्तते। अत्र शिष्टपदेन गृह्यते। अत्र मूले लिखितं नागेशेन असंदिग्धानुष्ठान सिद्ध्यर्थे अत्र शास्त्रे संदिग्धोच्चारण रूप आचार्य व्यवहारेण संदेह निवृत्तेः व्याख्यानानतिरिक्त निमित्तानपेक्षत्वं बोध्यते इति लिखितं। तत्र संदेहरहित प्रवृत्ति प्रयोजके अस्मिन् शास्त्रे, अस्मिन् व्याकरणशास्त्रे संदेहजनक अयोण घटक नकार कर्मक उच्चारण रूप आचार्य व्यवहारेण इयं परिभाषा ज्ञाप्यते। अत्र संदेह निवृत्तेः व्याख्यानानतिरिक्त निमित्तानपेक्षत्वं बोध्यते इति लिखितम्। अत्र ग्रंथकारेण एवं वक्तव्यं, सारल्येन वक्तव्यम्। अत्र वक्रोक्तिः कथं, तत्र व्याख्यानेनैव संदेहस्य निवृत्तिः करणीयः, संदेहस्य निवृत्तिः करणीया इत्येव वक्तव्यं। तत्र संदेह निवृत्तेः व्याख्यानानतिरिक्त निमित्तानपेक्षत्वं बोध्यते इति वक्रोक्तिः किमर्थम् इति जिज्ञासा उदेति। अस्यां जिज्ञासायाम् उच्यते अत्र इदं वक्रोक्तिः वर्तते, अस्याः वक्रोक्तेः प्रयोजनं वर्तते यत्र संदेहस्य निवृत्तिः व्याख्यानेन तद् अतिरिक्त प्रमाणेन च निवृत्तिः प्राप्ता चेत् तर्हि तत्र व्याख्यानेनैव संदेहस्य निवृत्तिः करणीया, न तु तदतिरिक्त प्रमाणेन करणीया इति बोधनाय अत्र ग्रंथकारेण नागेशभट्टेन वक्रोक्तिः प्रतिपादिता। अत्र किं मानम् इत्याकांक्षायाम् उच्यते। हृदयस्य हृल्लेखदण्डाशेषु अत्र हृदयस्य हृद आदेशः भवति। लेख इत्यादि शब्द, लेख यत् प्रत्यय अण् इत्यादि परेषु परतः अस्य सूत्रस्य सामान्यः अर्थः वर्तते। अत्र हृदयं लिखति इति हृल्लेखः इति अण् प्रत्ययं विधाय हृल्लेखः अपि भवति। घञ् प्रत्यय लेख शब्दस्य परतः अपि परे अपि हृल्लेख शब्दस्य सिद्धिः भवति। अत्र व्याख्यानेन अत्र लेखशब्दः घयन्तः वर्तते, आहुस्वित् अणन्तः वर्तते इति जिज्ञासा भवति। अत्र अण् शब्दस्य अण् प्रत्ययस्य उपादानं तु कृतमेव, अतः यदि अणन्तः स्वीक्रियते चेत् तर्हि अनन्तलेखशब्दः स्वीकर्तुं नैव शक्यते। यतोहि अण् प्रत्ययस्य ग्रहणं वर्तते, अतः प्रत्ययग्रहणे तदन्ताग्राह्याः अर्थात् प्रत्ययग्रहणे यस्मात् विहितस्तदादेः तदन्तस्य ग्रहणम् अनया परिभाषया अनंत तदादेः ग्रहणं भवत्येव, पुनः अनन्तलेखशब्दस्य ग्रहणं किमर्थम् इति जिज्ञासा भवति। अतः लेखग्रहणस्य वैयर्थ्यम् इति आगच्छति। तस्मात् व्याख्यानेन घयन्ते तात्पर्यं प्राप्तं, परन्तु ज्ञापकपरभाष्येण अनन्ते तात्पर्यं प्राप्तं। ततो हि ज्ञापकं कथमस्ति इत्याकांक्षायां भाष्यकारेण ज्ञापनं कृतं। तत्र लेखशब्दः अनन्तः एव वर्तते, घयन्तः नास्ति। कथमिति चेत् तत्र अनन्तः एव
अण् प्रत्ययस्य ग्रहणं कृतमेव, अतः प्रत्ययग्रहणे अस्मासु विदधादेशदन्तग्रहणम् अनया परिभाषया अनन्तदादेः ग्रहणं भवत्येव पुनः लेखग्रहणं, लेख इति अनन्तस्य ग्रहणं किमर्थम् इत्याकाङ्क्षायां तदेव व्यर्थं सद् अस्मान् बोधयति। उत्तरपदाधिकारे प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इमां परिभाषां बोधयति। अतः उत्तरपदस्य अधिकारः अस्मिन् सूत्रे आगच्छति, अतः उत्तरपदाधिकारः वर्तते। तत्र प्रत्ययग्रहणे अण् इति ग्रहणे तदन्तग्रहणं न भवति, अतः अण् इति प्रत्ययेन अनन्तस्य ग्रहणं न भवति। अतः तस्मात् अनन्तस्य लेख इत्यस्य उच्चारणं सार्थकम्। तस्मात् हृल्लेखः इति सिद्ध्यति इति भाष्यकारेण इति कृत्वा ज्ञापनं कृतम्। तथैव अग्रे भूतिकारः लिखति यथोत्तरमुनीनां प्रामाण्यम् इति वचनम् अस्याः परिभाषायाः अनुवादकं वर्तते इति भूतिकाराः लिखन्ति। अस्याः परिभाषायाः अस्य वचनस्य अर्थः वर्तते यथोत्तरमुनीनां प्रामाण्यं, पूर्वपूर्वमुनीनां तात्पर्यम् उत्तरोत्तरमुन्यभिप्रेते अर्थे वर्तते इति वर्तते। यदि पूर्वपूर्वमुनीनां तात्पर्यम् उत्तरोत्तरमुन्यभिप्रेते अर्थे न स्वीक्रियते चेत् तर्हि सर्वत्र सम्पूर्णे अस्मिन् शास्त्रे अप्रामाण्यापत्तिः। यतो कथमिति चेत् तत्र सुप्तिङन्तं पदम् इत्यत्र अन्तग्रहणम् अप्रामाणिकं भवति। तत्तत् सूत्रेषु बहुधा अत्र अप्रामाणिकत्वम् आगच्छति। अतः पूर्वपूर्वमुनीनां तात्पर्यम् उत्तरोत्तरमुनि अभिप्रेते अर्थे तात्पर्यं वर्तते इति अवश्यमेव अभ्युपेयम्। अस्य वचनस्य ज्ञापकं नागेशभट्टेन ज्ञापकसिद्धा इयं परिभाषा इदं वचनम् इति स्वीकृतं। कथं ज्ञापकं, कथम् अस्य वचनस्य यथोत्तरमुनीनां प्रामाण्यम् अस्य वचनस्य ज्ञापकं किम् इत्याकाङ्क्षायाम् उच्यते धिन्विक्रीण्व्योरच। अत्र धिन्वि धातु वर्तते। धिन्वि धातोः लट् लकारे तिप्रत्यये धिवि प्रीणने धातुः वर्तते। तत्र इति तोनुं धातोः इकारस्य इत्संज्ञालोपे सति नुमागमे धिन्व इति भवति। तस्मात् ति प्रत्यये धिन्वति इत्यवस्थायां धिन्विक्रीणिव्योरच इति सूत्रेण वकारस्य स्थाने अकारः भवति। धिन् अ ति उ विकरणमपि भवति। धिन् उ ति इत्यवस्थायाम् अकारस्य अतो लोपः इति सूत्रेण अकारस्य लोपः भवति। धिन् उ ति इति अवस्था जाता। तत्र धिन् उ ति इत्यत्र धिन् इत्यत्र उपधाभूतः यः इकारः वर्तते तस्य इकारस्य लोपः प्राप्तः, गुणः प्राप्तः। पुगन्तलघुपदस्य इति सूत्रेण इकारस्य गुणः प्राप्तः। तत् कथं न भवति इत्याकाङ्क्षायाम् अचः परस्मिन् पूर्वविधौ इति सूत्रेण अकारस्य लोपस्य अकारस्य स्थानिवद्भावः भवति। परनिमित्तको अजादेशः उकारनिमित्तीकृत्य अजादेशः वर्तते, अकारलोपरूप अजादेशः। तस्मात् स्थानिभूतात् अचः पूर्वत्वेन दृष्टविधिः वर्तते, गुणविधिः। तस्मिन् कर्तव्ये आदेशः स्थानिवद्भावो भवति। अतः अकारस्य स्थानिवद्भावात् अकारः आगच्छति, उपधायाम् इकारः न मिलति, अतः इकारस्य गुणः न भवति इति कृत्वा तत्र धिनोति धिन् ऊति इत्यवस्थायाम् उकारस्य सार्वधातुकार्धातुक इति सूत्रेण गुणे कृते धिनोति इति साधुतां याति। अत्र यदि धिनोति इत्यत्र अनेनैव सूत्रेण धिन्विक्रीण्वोरच इति सूत्रेण अत्र धिनोति अस्य प्रयोगस्य सिद्धिः विहिता। यदि अत्र न धातुलोपे आर्धातुके अनेन सूत्रेण गुरुभूतं कार्यं कृतं, पूर्वं तावत् वकारस्य स्थाने अकारं विधाय तस्य लोपः कृतः, तदपेक्षया केवलम् अनेन सूत्रेण वकारस्यैव साक्षात् लोपः करणीयः। तथा सत्यपि न धातुलोपे आर्धातुके इति सूत्रेण अस्य सूत्रस्य अर्थः भवति धात्वंसलोपे सति
आर्धातुके परतः धात्वंस लोपे गुणवृद्धि न भवतः। अत्र धात्वंसस्य वकारस्य साक्षात् लोपः क्रियते चेत् तर्हि धात्वंसस्य लोपः भवति वकारस्य लोपत्वात्। अतः धात्वंस लोपे गुणवृद्धिः न भवतः, अतः अत्र गुणः न भवति। अतः धिनोति अस्य प्रयोगस्य सिद्धिः आंजस्य न भवति। पुनः किमर्थम् अनेन सूत्रेण वकारस्य स्थाने अकारं विधाय तस्य लोपः इति गुरुभूतं कार्यं किमर्थं कृतं तदेव ज्ञापयति, अस्मान् बोधयति। यथोत्तरमुनीनां प्रामाण्यं पाणिनिना पूर्वं स्वस्मिन् मनसि स्वकीये मनसि एव पाणिनिभिः स्वकीये मनसि एव ज्ञातम् इदं मम वचनं भविष्यत्काले पतञ्जलिभिः प्रत्याख्यानं क्रियते। अतः अनेन सूत्रेण न धातुलोपे आर्धातुके अनेन सूत्रेण अस्य प्रयोगस्य सिद्धिः नैव करणीया इति तैः पूर्वमेव ज्ञातं पाणिनिभिः। अतएव अस्य न धातुलोपे आर्धातुके अस्य वचनस्य खण्डनं भविष्यत्काले भविष्यति इति तैः ज्ञातं। तस्मात् न धातुलोपे आर्धातुके इति सूत्रेण तस्य प्रयोगस्य सिद्धिः नैव विहिता, अपितु धिन्विक्रीणिवोर च अनेनैव सूत्रेण वकारस्य स्थाने अकारं विधाय तस्य लोपः कृतः इति व्यवहारः एव बोधयति यथोत्तरमुनीनां प्रामाण्यम् इति वर्तते, इति ज्ञापकं वर्तते। परन्तु इदानीं भूतिकारः तात्याशास्त्री महोदयः तस्य नागेशस्य मतं खण्डयति। तन्न इत्युक्त्या तत्र स्वकीयवचनस्य स्वकीयैः वचनैः खण्डनं न भवति। कोऽपि पुरुषः स्वस्य वचनस्य कश्चिदपि खण्डनं स्यात्, एतदर्थं वचनानां रचना नैव क्रियते। अतएव भूतिकारेण लिखितं स्वस्य स्वाप्रामाण्य साधकत्व अनुचित्यात्। मम मते तु भूतिकारा लिखति, मम मते तु शिव उच्चारित णकारानुबन्धेन व्याख्यात्रिवचसः प्राबल्यबोधनात् न दोषः। भूतिकारस्य मते तु उत्तरोत्तरमुनीनां वचने प्रामाण्यम् अधिकं वर्तते पूर्वमुनि अपेक्षया। यतोहि वचनानि प्रामाणिकानि भवन्ति। कथमिति चेत् तैः अधिकः परिश्रमः क्रियते व्याख्याकारैः, अतः तेषां वचने अधिकं प्रामाण्यं वर्तते इति कृत्वा तत्र स्वस्य स्ववचनैः स्वस्य स्वप्रामाण्य असाधकत्वं नास्ति इति इत्याकारकदोषः नास्ति इति कृत्वा भूतिकारः वदति। एवञ्च अणुदित् सवर्णस्य इति सूत्रं परिहाय सर्वत्र पूर्वेण अणग्रहणं पूर्वनकारं यावत् अणप्रत्याहारः गृह्यते। अणुदित् इति सूत्रं परिहाय एवञ्च इण्ग्रहणं परेण इण्ग्रहणं पर्णकारं यावत् गृह्यते इति भाष्यकारेण लण्सूत्रे उक्तम् इति मूले नागेशभट्टेन लिखितं वर्तते। यतोहि अत्र पूर्वनकारं यावदेव अण्ग्रहणं कर्तव्यम् इत्यत्र बहूनि सूत्राण्यपि प्रमाणानि सन्ति। यथा ऋत उत् इत्यत्र उत् इत्यत्र तपरकरणं वर्तते, तपरकरणं ज्ञापयति। यदि तपरकरणं ऋत उत् इत्यत्र रि इत्यत्र तपरकरणं वर्तते तदेव ज्ञापयति। यदि ऋकारः अण्पदेन पूर्वनकारं यावदेव गृह्यते चेत् तर्हि तस्य अयि उण् इत्यत्र ऋकारस्य अप्रवेशात् अण्पदेन ऋकारस्य ग्रहणं नैव भवति। अतः अणुदित् सूत्रेण सवर्णानां बोधः ऋकारेण न भवति। तस्मात् ऋत् इत्यत्र तपरकरणं किमर्थं तदेव बोधयति। अण्पदेन अतः अण्ग्रहणं पूर्वेण गृह्यते, पूर्वेण अण्ग्रहणं सर्वत्र
अणुदि सवर्णश्चाप्रत्ययः इति सूत्रं परित्यज्य सर्वत्र अण्ग्रहणं पूर्वणकारपर्यन्तं गृह्यते, इण्ग्रहणं च पर्णकारं यावत् गृह्यते इति भाष्यव्याख्यानेन निश्चयः भवति। अतः एवं प्रकारेण प्रकारकव्याख्यानेन इण्ग्राहकसूत्रेषु सन्देहस्य निवृत्तिः भवति। अनन्तरं च सूत्राणाम् आञ्जस्येन शाब्दबोधः भवत्येव, नास्ति कापि क्षतिः इत्युक्त्वा विरमामि। नमो नमः, धन्यवादः।